जवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। घोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। वन्दे वानरनारसिंहखगराट्क्रोडास्ववक्राञ्चितम् नानालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचाम्। हस्ताब्जैरशिखेटपुस्तकसुधाभाण्डं कुशाद्रीन्हलं खड्वाङ्गं फणिवृक्षधृत् दशभुजं सर्वारिगर्वापहम्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहम् सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभम्। लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्मै जनकात्मजायै। नमोऽस्तु रुद्रेन्दुयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्तां मारुतात्मजम्। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अरयित्वा पुरीं लङ्काम् अभिवाद्य च मैथितं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसाम्। धर्मात्मा सत्यसन्धश्च रामो दाशरथिरथी पौरुषे च अप्रतिद्वन्द्वः शरैनं जहि रावणिम्। स्वकृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यः ददामि एतद्व्रतं मम।